जन्तुवो जलदश्यामाः सारङ्गज्याघातकर्कशाः त्रैलोक्यमण्डपस्तम्भाः चत्वारो हरिबाहवः। काव्यप्रकाशे लक्षणाप्रकरणं विचार्यमाणं वर्तते। तत्र लक्षणायाः प्रकारान्तरेण चत्वारः भेदाः प्रतिपादिताः। गौणी सारूपा, गौणी साध्यवसाना एवं शुद्धा सारूपा, शुद्धा गौणी, शुद्धा साध्यवसाना च। एतेषां चतुर्णां लक्षणाभेदानाम् उदाहरणानि प्रतिपादितानि। गौरवाहिकः इति सारूपायाः गौण्याः उदाहरणं, गौरयम् इति साध्यवसानायाः गौण्याः उदाहरणं वर्तते। एवं आयुर्घृतम् इति शुद्धायाः सारूपायाः उदाहरणं विद्यते। आयुर्वेदम् इति शुद्धायाः साध्यवसानायाः उदाहरणं दत्तम्। तत्र सारूपालक्षणा, साध्यवसानालक्षणा इति यत्र भवति तत्र प्रयोजनं किं वर्तते इति विचारयितुम् अग्रिमः ग्रन्थः अस्ति। अत्र गौणभेदयोः भेदेपि तादृप्यप्रतीतिः सर्वथैव अभेदागमश्च प्रयोजनम्। शुद्धभेदयोस्तु अन्यवैलक्षण्येन अव्यभिचारेण च कार्यकारित्वादि प्रयोजनम् एष ग्रन्थः वर्तते। तर्हि गौण्याः लक्षणायाः यौ द्वौ भेदौ स्तः, सारूपा साध्यवसाना च, तत्र प्रयोजनं किं वर्तते लक्षणायाः इति विचारणाय उच्यते यत् गौणी सारूपा लक्षणा या भवति तस्याः प्रयोजनम् अस्ति तादृप्य प्रतीतिः। अत्र गौण्यां सारूपायां भेदः वास्तवः भवति। यथा गौरवाहिकः इत्यत्र गोशब्दः, गोपदार्थः अन्यः वर्तते, वाहिकपदार्थश्च अन्यः, द्वयोः भेदः अस्ति। एवं भेदे सत्यपि वाहिकपदार्थे तादृप्यस्य प्रतीतिः प्रयोजनं वर्तते। वाहिके तादृप्यस्य बोधनं
प्रयोजनम् अस्ति तादृप्यं किं वर्तते। तर्हि अत्र वक्तुं शक्यते उपमानतावच्छेदकं तादृप्यम उच्यते इति एकं मतम् अस्ति। बाहिके गोत्वस्य प्रतीतिः एव तादृप्य प्रतीतिः। गौः उपमानं वर्तते, तत्र यः गोत्वधर्मः वर्तते तस्यैव गोत्वधर्मस्य व्यञ्जनया बाहिके प्रतीतिं जनयितुम् अत्र लक्षणा आश्रिता अस्ति। अत्र उपमानं गौः वर्तते, उपमानता गवी अस्ति। उपमानतायाः गोनिष्ठायाः उपमानतायाः अवच्छेदकम् अत्र गोत्वं भवति। तस्य गोत्वस्य प्रत्यायनं बाहिके भवति। गोत्ववान् बाहिकः इति वैयञ्जनिकः बोधः भवति। व्यञ्जना प्रयोज्यः एष बोधः भवति। एवं उपमानतावच्छेदकम् अथवा विषयितावच्छेदकम् इति वक्तुं शक्यते। यतो हि आरोप्यमानः गोपदार्थः विषयी उच्यते। आरोपस्य आश्रयः बाहिकः अत्र विषयः वर्तते। अतः गोनिष्ठाया वर्तते विषयिता, तस्याः विषयितायाः अवच्छेदकं यत् वर्तते गोत्वं, तस्य प्रत्यायनम् अत्र सारूपालक्षणायाः गौण्याः सारूपालक्षणायाः प्रयोजनम् अस्ति। एवं तादृप्यं किं तो विषयितावच्छेदकम्। आरोप्यमानतावच्छेदकम् उपमानतावच्छेदकम् तादृप्यम्। तो गोत्ववान् बाहिकः इति प्रतीतिः या वर्तते, यत् ज्ञानं वर्तते, तदेव ज्ञानं सारूपालक्षणायाः प्रयोजनम् अत्र अस्ति। एवं तादृप्य शब्दस्य एकः अर्थः अस्ति विषयितावच्छेदकम् अथवा उपमानतावच्छेदकम्। तादृप्य शब्दस्य अपरः अपि अर्थः कृतः वर्तते। स वर्तते उपमानतावच्छेदक समानाधिकरणः धर्मः तादृप्यं वर्तते। अर्थात गोत्वेन सह वर्तमानाः गवितिष्ठन्तः ये जाड्यमान्द्यादयः गुणाः सन्ति, गोगताः ये गुणाः सन्ति, ते गुणाः एव तादृप्य शब्देन निगद्यन्ते। अतः एतन्मते बाहिके गोगत जाड्यमान्द्यादि गुणवान् बाहिकः इति प्रतीति भवति। अर्थात बाहिके गोगत
जाड्यमान्द्यादि गुणानां प्रत्यायनं बोधनं प्रयोजनम् अत्र वर्तते। इत्थं तादृप्य शब्दस्य द्विधा व्याख्यानम् अस्ति। उपमानतावच्छेदकं तादृप्यम् अथवा उपमानतावच्छेदक समानाधिकरण जाड्यादि रूपः धर्मः तादृप्यम्। उपमानगतः एव यः धर्मः वर्तते जाड्यादि रूपः स एव तादृप्यपदेन निगद्यते। इत्थं सारूपायां गौण्यां लक्षणायां द्वयोः पदार्थयोः भेदः भवति। एवं भेदे सत्यपि तादृप्यस्य प्रतीतिः व्यञ्जनया तत्र जायते। विषये उपमेये तादृप्यस्य प्रतीतिः। कस्य तादृप्यस्य? तर्हि उपमानतावच्छेदक गोत्वस्य अथवा उपमानतावच्छेदक गोत्वेन सहचारी गोगतः यः वर्तते धर्मः जाड्यादि रूपः तस्य प्रतीतिः प्रयोजनं भवति। एवं गौर्बाहिकः इत्यत्र वैयञ्जनिकः बोधः द्विधा भवति। गोत्ववान् बाहिकः इति अथवा गोत्वसहचारी जाड्यादि गुणवान् बाहिकः इति बोधः भवति। अयमेव बोधः लक्षणाश्रयणस्य प्रयोजनं वर्तते। तदेव उक्तम् अत्र गौणभेदयोः भेदेपि तादृप्य प्रतीतिः। तो तादृप्य प्रतीतिः सारूपास्थले भवति, किंतु साध्यवसानास्थले उपमानवाचक पदेनैव विषयवाचक पदेनैव उपमानस्य विषयिनः वा उपस्थितिः भवति। एवं विषयस्य बाहिकादेः अपि च उपस्थितिः भवति। अतः तत्रापि गोपदेन उपस्थितयोः गोबाहिकयोः भेदः तु अस्ति। भेदेपि भेदः भवति, किंतु तत्र प्रयोजनं वर्तते सर्वथा भेदावगमः। साध्यवसानायां गौण्यां वैयञ्जनिकः बोधः भविष्यति। अयं बाहिकः गवा सर्वथायभिन्नः वर्तते। ईषदपि भेदः नास्ति। ईदृशस्य बोधस्य श्रोतरि जननं लक्षणायाः प्रयोजनं वर्तते। यदा वक्ता गौरवाहिकः इति वदति तदा तस्य तात्पर्यं भवति यत् श्रोता एवं जानीयात् यत् बाहिके गोत्वं वर्तते अथवा गोत्व सहचारी गुणः बाहिके वर्तते। किंतु साध्यवसानायां वक्ता विवक्षति वक्तुम् इच्छति यत् श्रोता जानीयात् अयं बाहिकः गवा
सर्वथा अभिन्नः वर्तते। केनापि प्रकारेण भेदः नास्ति। गोः सर्वथा भेदः अत्र बाहिके वर्तते। इत्थं गौण्यां सारूपायां प्रयोजनं भवति तादृप्य प्रतीतिः, एवं गौण्यां साध्यवसानायां प्रयोजनं भवति सर्वथा भेदावगमः। सर्वैः प्रकारैः अभेदस्य अवगमः ज्ञानं प्रयोजनं भवति। अत्र गौणभेदयोर्भेदेपि तादृप्य प्रतीतिः सर्वथैव अभेदावगमश्च प्रयोजनम् इति वाक्येन मम्मटः सूचितवान् यत् गौण्याः सारूपायाः प्रयोजनं किं भवति, एवं गौण्याः साध्यवसानायाः प्रयोजनं किं भवति इति। अग्रिमा या पंक्तिः वर्तते तत्र शुद्धसारूपायाः शुद्धसाध्यवसानायाश्च प्रयोजनं प्रतिपाद्यते। यदर्थं वक्ता शुद्धां सारूपां शुद्धां साध्यवसानां वा लक्षणाम् आश्रयति, तस्य प्रयोजनस्य प्रतिपादनं शुद्धभेदयोस्तु इत्यादि वाक्येन वर्तते। अत्र आयुर्घृतम् इति शुद्धायाः सारूपायाः उदाहरणं वर्तते। तत्र आयुष्कारणाभिन्नं मुखम्, आयुष्कारणाभिन्नं घृतम् इति लाक्षणिकः बोधः भवति। तदनन्तरं व्यञ्जनया बोध्यते यत् आयुषः कारणानि यद्यपि बहूनि सन्ति, तथापि घृतम् आयुषः विलक्षणम् अन्येभ्यः कारणेभ्यः विलक्षणं कारणं वर्तते, विशिष्टं कारणं वर्तते, उत्कृष्टं कारणं वर्तते इति बोधः तत्र भवति। आयुषः कारणानि भूयांसि सन्ति, बहूनि सन्ति, बहूनि द्रव्याणि सन्ति, बहूनि खाद्यानि सन्ति, येषां भक्षणेन आयुः जन्यते। तो आयुः प्रति कारणत्वम् अन्येषामपि वर्तते, घृतभिन्नानामपि वर्तते। किन्तु आयुर्घृतम् इति आयुष्त्वस्य आरोपः घृते यः कृतः वर्तते, तत्र प्रयोजनं वर्तते घृत इदं बोधनं यत् घृतम् अन्येभ्यः आयुष्कारणेभ्यः विलक्षणम् आयुष्कारणम् अस्ति। तदेव अत्र उच्यते
शुद्ध भेदयोस्तु अन्य वैलक्षण्येन कार्यकारित्वादि। घृते आयुरूप कार्यकारित्वम् अस्ति। आयुरूपं यत् कार्यं वर्तते तत्कारित्वम् अर्थात् तज्जनकत्वं घृते अस्ति। किंतु तत्कार्यकारित्वम् आयुरूप कार्यजनकत्वं यदस्ति तत्तु घृतभिन्नेष्वपि पदार्थेषु संभवति। किंतु घृते यत् वर्तते आयुरूप कार्यकारित्वं तत्तु घृतभिन्न पदार्थनिष्ठ कार्यकारित्वात् विलक्षणं वर्तते, भिन्नं वर्तते। उत्कृष्टं कारणम् अस्ति घृतम्। आयुषः उत्कृष्टं कारणं घृतम्। अन्येभ्यः कारणेभ्यः उत्कृष्टं कारणं घृतम् इति बोधः अत्र भवति। आयुरूप कार्य जनकत्वं घृते तादृशं वर्तते यादृशम् अन्यत्र भोज्य पदार्थेषु नास्ति। तदेव उक्तम् अन्य वैलक्षण्येन कार्यकारित्वादि घृते अस्ति इति बोधनम् एव शुद्ध सारोपालक्षणाश्रयणस्य प्रयोजनम्। वक्ता विवक्षति यत् श्रोता जानीयात् यत् घृते या आयुषः कारणता वर्तते सा तु अन्य वस्तुनिष्ठ कारणता तो विलक्षणा वर्तते। एवं शुद्ध सारोपायाम अन्य वैलक्षण्येन कार्यकारित्वादेः बोधनं प्रयोजनं भवति। किंतु यदा साध्यवसाना शुद्धा साध्यवसाना लक्षणा आश्रियते आयुरेवेदम् इति तर्हि अत्र आयुरिति शब्देनैव घृतस्यापि उपस्थितिः भवति, आयुषश्च उपस्थितिः भवति। एक पदोपस्थाप्यत्वम् अत्र आयुषि घृते च भवति। अत्र वक्ता बोधयितुम् इच्छति यत् आयुषः अन्यानि यानि कारणानि सन्ति तानि आयुः प्रति कदाचित् व्यभिचरन्ति। अर्थात आयुः कदाचित् जनयितुं शक्नुवन्ति कदाचिच्च न शक्नुवन्ति। आयुर्जननं प्रति घृतभिन्नानां कारणानां व्यभिचारोऽपि संभवति। किंतु घृतं कदाचिदपि आयुः प्रति न व्यभिचरति। अतः अत्र वैयञ्जनिकः बोधः भवति घृतम् आयुषः अव्यभिचरितं कारणं वर्तते। अवश्यमेव घृतं
आयुः जनयति। घृतनिष्ठा आयुर्जनकता कदाचिदपि न व्यभिचरति। घृते आयुषः जनकतायाः अभावः कदाचिदपि भवितुं नार्हति। एवं घृते अव्यभिचारेण आयुरूप कार्यकारित्वं वर्तते इति बोधयितुम् इच्छति वक्ता। तो अव्यभिचारेण कार्यकारित्वादि बोधनम साध्यवसानायां शुद्धायां प्रयोजनं भवति। इत्थम् अत्र लक्षणा पूर्वं द्विधा विभक्ता। अत्र प्रसंगे गौणी शुद्धा च। तत्र गौण्याः द्वौ भेदौ कृतौ सारूपासाध्यवसाना च। गौरवाहिकः गौरयम् इति उदाहरणं दत्तम्। पुनः शुद्धायाः अपि सारूपासाध्यवसाना इति भेदद्वयं कृतं। गौरवाहिकः गौरयम् इति च उदाहरणं दत्तम्। एवम् अत्र चतस्रीणां लक्षणानां चत्वारि उदाहरणानि सन्ति। तत्र गौरवाहिकः इत्यत्र वाहिके गोत्वरूपस्य तादृप्यस्य अथवा गोत्वसहचारी जाड्यादि गुणरूपस्य तादृप्यस्य प्रतीतिः प्रयोजनं वर्तते। गौरयम् इत्यत्र बाहिके गवा सर्वथा अभेदस्य बोधनं प्रयोजनं वर्तते। आयुर्घृतम् इत्यत्र शुद्धसारूपायाः लक्षणायाः उदाहरणे घृते आयुषः अन्येभ्यः कारणेभ्यः वैलक्षण्यस्य भिन्नत्वस्य उत्कर्षस्य च बोधनं प्रयोजनम् अस्ति। आयुरेवेदम् इत्यत्र च घृतम् आयुः प्रति अव्यभिचारी कारणं वर्तते। यः घृतं सेवते तस्य आयुः वर्धते एव। आयुः तस्य जन्यते एव इति प्रयोजनत्वेन यत्र प्रतिपाद्यते। इत्थं काव्यप्रकाशे आभ्यां द्वाभ्यां वाक्याभ्यां चतुर्षु उदाहरणेषु प्रयोजनं किम् इति प्रतिपादितम्। पुनः अग्रिमः ग्रन्थः वर्तते क्वचित् तादर्थ्यात् उपचारः। अग्रे
तत्र संबंधांतरेण यत्र भवति लक्षणा, ये प्रसिद्धाः संबंधाः सन्ति तन्मूलायाः लक्षणायाः उदाहरणानि दीयन्ते। क्वचित् तादर्थ्यात् उपचारः भवति। उपचारः आरोपः भवति तादर्थ्यात्। विषयिनः अभेदारोपः सामानाधिकरण्येन प्रयोगः वा तादर्थ्यात् भवति। यथा इंद्रार्थः स्थूणा इंद्रः इति। स्थूणा शब्दस्य अर्थः स्तंभः वर्तते। यज्ञे अनेके स्तंभाः भवन्ति। तत्र यस्मिन् स्तंभे इंद्रः आहूयते, इंद्रः पूज्यते, यः स्तंभः इंद्राय कल्पितः भवति, तस्मिन्नेव स्तंभे इंद्र शब्दस्य क्वचित् प्रयोगः भवति। स्तंभम् एव निर्दिश्य स्थूणाम् एव निर्दिश्य कश्चित् वक्ता वदति अयम् इन्द्रः, अयम् स्थूणा इन्द्रः, अथवा स्थूणा इति न वक्तव्यं यदा तदा साध्यौ सा न भविष्यति इन्द्रः। अत्र इंद्राय कल्पितः स वर्तते स्तंभः। अतः इंद्र शब्दस्य यः वर्तते वाच्यार्थः, तस्य तादर्थ्य नामकः संबंधः स्थूणया वर्तते। एवं तादर्थ्य संबंधेन अत्र इंद्रस्य उपचारः आरोपः स्थूणायां कृतः। इंद्रवत् अयमपि पूजनीयः वर्तते। इंद्रः यथा फलं प्रयच्छति तथैव स्थूणापि फलं प्रयच्छति। स्थूणायां पूज्यत्वस्य बोधनम् अत्र भवति। प्रयोजनम् एवं स्थूणा इंद्रः इति यदा उच्यते तदा तो सारूपालक्षणा भवति। यदा तु स्थूणा इति न उच्यते इंद्रः इत्येव उच्यते तर्हि साध्यवसाना लक्षणा भवति। अत्र मुख्यार्थलक्ष्यार्थयोः संबंधः वर्तते तादर्थ्यम्। एवं स्थूणायां प्रयुक्तः इंद्र शब्दः अत्र लाक्षणिकः तादर्थ्य संबंधः। क्वचित् स्वस्वामी भावात् संबंधात् उपचारः भवति, लक्षणा भवति।
उपचार शब्दस्य अर्थः लक्षणापि वर्तते, आरोपः अपि वर्तते। तो स्वस्वामी भावात् लक्षणा भवति, यथा राजकीयः पुरुषः राजसंबंधी कश्चन पुरुषः गच्छति। पुरुषे राजशब्दस्य प्रयोगः क्रियते, अयं पुरुषः राजा इति। तो अयं पुरुषः राजा इति यदा प्रयोगः तदा तो भविष्यति सारोपा।